स्फुरत्सहस्रारशिखातितीव्रं सुदर्शनं भास्करकोटितुल्यं सुरद्विषाम्राणविनाशि विष्णोः चक्रं सदाहं शरणं प्रपद्ये। विष्णोर्मुखोत्थानिलपूरितस्य यस्य ध्वनिर्दानवदर्पहन्ता तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये। हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभिमृष्टां गदां सदाहं शरणं प्रपद्ये। रक्षोऽसुराणां कठिनोग्रकण्ठ छेदक्षरच्छोणितदिग्धधारं तं नन्दकं नाम हरेः प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये। यज्ञानिनादश्रवणात् सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्यासनिबाणवर्षि शार्ङ्गं सदाहं शरणं प्रपद्ये। इमं हरेः पञ्चमहायुधानां स्तवं पठेत् यो निदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि नश्यन्ति सुखानि सन्ति। वनेरने शत्रुजलाग्निमध्ये यदृच्छयापत्सु महाभयेषु इदं पठं स्तोत्रमनाकुलात्मा सुखी भवेत् तत्कृत सर्वरक्षः। सशङ्खचक्रं सगदाशिशार्ङ्गं पीताम्बरं कौस्तुभवच्च चिह्नं श्रियासमेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये। जले रक्षतु वाराहः स्थले रक्षतु वामनः पटव्यां नारसिंहश्च सर्वतः पातु केशवः।